पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम मनोज्ञा। अहं फ्रीमाण्ट् संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। अमेरिकादेशे अक्टोबर् मासः हिन्दूपरम्परामासः इति आचर्यते। राज्यशः नगरशः च स्थानीयसर्वकारैः एतन्निमित्तं मान्यतापत्राणि समर्प्यन्ते इति मोदकरः विषयः। मासिकभाषणमाला शृङ्खलायाः अङ्गत्वेन हिन्दूपरम्परामासः इति विषयं पुरस्कृत्य आयोजिते अद्यतने कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम् अस्ति। आदौ न्यूयार्क् प्रदेशतः अश्विनी भगिनीम् एकं संस्कृतगीतं गातुम् आह्वयामि। नमस्ते अश्विनी भगिनी। जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः। नाद ब्रह्ममयि जय वागीश्वरी नाद ब्रह्ममयि जय वागीश्वरी शरणं ते गच्छामः। जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः। त्वमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा। त्वमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा। नवरसमधुरा कविता मुखरा नवरसमधुरा कविता मुखरा स्मितरुचिरुचिराभरणा। जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः। आसीना भव मानसहंसे कुन्दतु हि न शशिधवले। आसीना भव मानसहंसे कुन्दतु हि न शशिधवले। हर जडता कुरु बोधिविकासम् हर जडता कुरु बोधिविकासम् सितपङ्कजतनु विमले। जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः। ललितकलामयि ज्ञानविभामयि वीणापुस्तकधारिणी
ज्ञानविभामयि वीणापुस्तकधारिणी मथिरास्थां नो तव पदकमले मथिरास्थां नो तव पदकमले ऐकुण्ठाविषहारिणी जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः नाद ब्रह्ममयि जय वागीश्वरी नाद ब्रह्ममयि जय वागीश्वरी शरणं ते गच्छामः जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः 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 प्रणमामः। धन्यवादः अश्विनी भगिनी। अग्रे अद्यतनभाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं दूरस्थशिक्षणविभागस्य कार्यकर्त्रीं विद्या भगिनीं निवेदयामि। नमस्ते। उत्तिष्ठत जाग्रत प्राप्यवरान् निबोधत इति उपनिषदः वाक्यं मुमुक्षूणां मार्गदीपिका। उत्तिष्ठत जाग्रत प्राप्तिपर्यन्तं मा विरमत इति विवेकवाणी आत्मोद्धाराय समाजोद्धरणाय च प्रेरणा डिण्डिमः। संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु इति उद्घोषेण बहुमुखं समाजजागरणं साधितवत्सु अग्रगण्यः अद्यतनवक्ता श्रीमान् च मु कृष्णशास्त्री महोदयः। प्रेरणात्मकविषयोपस्थापनेन प्रोत्साहकरभाषणेन भावोद्दीपकेन कण्ठध्वनिना क्षात्रतेजसा च संस्कृतसेवानिरतः अयं ग्रामात् ग्रामं देशात् देशं च गच्छन् संस्कृतं प्रसारयति। वयं धीरभगीरथवंशीयाः इति अस्मान् स्मारयति। भगीरथप्रतिमैः कृष्णशास्त्रिप्रभृतिभिः अवनितलं पुनरवतारितया संस्कृतगङ्गाधारया आप्लावितेषु अन्यतमा अहम्। मया भवतां पुरतः शास्त्रिमहोदयस्य कीर्तिः किञ्चित् एव श्राविता। महोदयस्य परिचयम् एकस्मिन् निमेषे कर्तुं न शक्यते, तथापि स्थूलरूपेण वदामि। महोदयः तस्य अन्ये द्वित्रसहपाठिनः च तिरुपतिविश्वविद्यालये अध्ययनं कृत्वा संस्कृतपत्रिकां प्रकाशयितुम् इष्टवन्तः। तदा तां पत्रिकां पठितुं कति जनाः समर्थाः इति मार्गदर्शकः कश्चन एतान् पृष्टवान्। ततः मथनम् आरभत। तादृशान् जनान् तादृशं समाजं च जनयितुं संस्कृतेन दैनन्दिनजीवने प्रयोगे भवितव्यम् इति मत्या ते धीराः संस्कृतेन सम्भाषणम् एव उपायः इति सङ्कल्पितवन्तः। एवम् आसीत् संस्कृतभारत्याः संस्थापनम्। सम्भाषणात् शास्त्रपर्यन्तम् इत्युक्ते संस्कृतेन व्यवहारं कुर्वन्तः जनाः शास्त्राणाम् अध्ययनं कुर्वन्तु इति आदर्शचिन्तनेन संस्कृतप्रीतिमतीं चमूम् एव रचितवती अधुना एषा संस्था। 17-द्विसहस्रतमे संवत्सरे महोदयः पद्मश्रीविरुदेन अलङ्कृतः। अधुना
संस्कृत प्रमोशन फाउंडेशन इत्यस्याः संस्थायाः ट्रस्टी सेक्रेटरी च अस्ति। इदानीं साक्षात् महोदयस्य वचनानि शृणुमः। अस्मान् बोधयतु इति प्रार्थना महोदय। भवद्भ्यः सर्वेभ्यः संस्कृतानुरागिभ्यः संस्कृतप्रेमिभ्यः मम नमस्काराः। अद्य अहं प्रार्थितः यत् संस्कृत्याः विषये परम्परायाः विषये किञ्चित् वक्तव्यम् इति। तत्र विषयः एवं सूचितः यत् पवित्रा संस्कृतिः अविच्छिन्ना परम्परा च इति। तस्य अर्थः एवमस्ति, हिन्दू संस्कृतिः अविच्छिन्ना सांस्कृतिक परम्परा च इति विषयः इति अहं भावयामि। वयं सर्वे अपि एकं प्रार्थनाश्लोकं वदामः। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम् इति। एषः प्रार्थनाश्लोकः अपि अस्ति, सङ्कल्पश्लोकः अपि अस्ति। किं कर्तव्यम् इत्यपि बोधयति, किं कार्यम् इत्यपि बोधयति, किञ्च लक्ष्यं किम् इत्यपि बोधयति, मार्गम् अपि निर्दिशति। तर्हि एतस्मिन् विषये भाषितुं वस्तुतः अहम् अधिकारी नास्मि। मम अध्ययनम् अपि एतस्मिन् विषये अल्पमेव अस्ति। वस्तुतः शतावधानी आर् गणेशः, सन्मान्य मणिद्रविड शास्त्री, मान्य देवदत्त पाटील, श्रीमान कोटेमने रामचंद्र भट्ट एतादृशाः विद्वांसः एतद्विषये सुष्ठु वक्तुं शक्नुवन्ति, आधिकारिकरूपेण वक्तुं शक्नुवन्ति। परन्तु अहं सूचितः इति कारणेन यथामति यत्किञ्चित् अद्य निवेदयामि। तत्र आरम्भे एव कतिचन पुस्तकानि भवताम् एतद्विषये उपकारकाणि कानि इति वदामि। यदि हिंदी भाषया पठितुमिच्छन्ति तर्हि पुस्तकत्रयम् अत्युत्तमम् अस्ति। राष्ट्रीय स्वयंसेवक संघस्य प्राक्तनः अखिल भारत बौद्धिक प्रमुखः श्रीमान रंगाहरि महोदयः धर्म और संस्कृति इति एकं पुस्तकं लिखितवान्। उत्कृष्टं पुस्तकं, सद्यः प्रकाशितम्। प्राचीनमस्ति पंडित श्रीपाद दामोदर सातवलेकर महोदयस्य भारतीय संस्कृतिः इति। हिंदी भाषायां मराठी भाषायां च अस्ति। पंडित श्री राम शर्मा महोदयः यः गायत्री परिवारस्य संस्थापकः, तस्य भारतीय संस्कृतिक शाश्वत तत्व इति एवं किञ्चन पुस्तकमस्ति। बहु विस्तृतं संपूर्णं विचारं ददाति। तथैव कर्नाटकस्य श्रेष्ठ विद्वान् आसीत्, ज्ञानपीठ प्रशस्ति पुरस्कृतः श्रीमान डी.वी. गुंडप्पा महोदयः, डीवीजी इति नाम्ना सह प्रसिद्धः। तस्य संस्कृतिः इति किञ्चन पुस्तकं कन्नड भाषायाम् अस्ति। रंगाहरि महोदयस्य पुस्तकमपि सद्यः कन्नड भाषायां प्रकाशितमस्ति, साहित्य संगमद्वारा प्रकाशितम्। एतादृशानि पुस्तकानि अपि संस्कृत्याः अर्थं भावम् अवगन्तुम् उपकारकाणि भवन्ति। यत्किमपि पुस्तकं प्राप्य भवन्तः पठन्ति चेत् उत्तमं भवेत्। हिंदू समाजः तु क्षेत्रमस्ति, हिंदू धर्मः तु आधारतत्त्वमस्ति। हिंदू धर्मस्य आधारेण
तस्य तात्विक आधारेण एव संस्कृत्याः विकासः भवति। संस्कृतिः इति शब्दः सम्भवतः प्राचीनकाले अस्मिन् अर्थे बहुशः न प्रयुक्तः स्यात् इति चिन्तयामि। इंग्लिश भाषायां कल्चर इति शब्दः यः प्रयुज्यते तत्सम्बद्धानां विषयाणां भारते आङ्ग्लभाषायाः आगमनानन्तरं यदा भारतीयभाषासु अनुवादः अभवत् तदा कल्चर इत्यस्य विषयस्य समीपस्थः शब्दः कः इति दृष्ट्वा संस्कृतिः इति शब्दं तदा अनुवादसन्दर्भे प्रयुक्तवन्तः इति अहं चिन्तयामि। तदारभ्य संस्कृतिः इति शब्दः कल्चर इत्यर्थे प्रसिद्धः जातः। तर्हि वस्तुतः प्राचीनकाले कः शब्दः एतस्मिन् अर्थे प्रयुज्यते स्म इति पृष्टे सति बहुशः आचारः, संस्कारः इत्यादि शब्दाः प्रयुज्यन्ते स्म। तत्र वस्तुतः संस्कारः इति शब्दः अत्यन्तं महत्वपूर्णः। संस्कृतिशब्देन उच्यमानः अर्थः संस्कारशब्देन एव अस्माकं शास्त्रेषु साहित्येषु उक्तः अस्ति। तर्हि संस्कृति इत्यस्य विषयस्य अवगमनाय केचन क्लेशाः एतदर्थमस्ति यत् बहवः आङ्ग्लशब्दाः समानार्थकरूपेण जनैः अद्य प्रयुज्यमानाः सन्ति। यथा धर्मः इति रिलीजियन इत्यर्थे प्रयुज्यते, पुनश्च धर्मः इति शब्दः अद्य धर्मः इत्यस्य समानार्थकः शब्दः इंग्लिश भाषायां नास्ति। तथैव संस्कारः इत्यस्यापि समानार्थकः शब्दः आङ्ग्लभाषायां नास्ति। किमर्थं नास्ति इति पृष्टे सति एतादृशाः ये शब्दाः धर्मः, संस्कृतिः, पुण्यं, पापम्, अध्यात्मम् इत्यादयः एते शब्दाः, विचाराः, तत्त्वानि भारतात् बहिः कुत्रापि कस्यामपि भाषायां, कस्मिन्नपि साहित्ये, कस्मिन्नपि तत्त्वशास्त्रे न आसीत् इति कारणेन जनाः यदा भारतीयकृतीनाम् आङ्ग्लभाषायाम् अनुवादं कृतवन्तः, पुनः वैदेशिककृतीनां ग्रन्थानां भारतीयभाषासु अनुवादः जातः, एवं द्विधा सन्दर्भद्वये अपि शब्दानाम् अर्थविपर्ययः जातः। तेन अद्य आङ्ग्लमाध्यमेन अधीतवताम्, आङ्ग्लमाध्यमेन भारतीय दर्शनस्य अवगमनं ये कृतवन्तः तेषां सर्वेषाम् अद्य भारतीयं मूलं विचारम् अवगन्तुं, भावम् अवगन्तुं कश्चन क्लेशः भवति इति अपि अस्माभिः अवगन्तव्यम्। अतः संस्कृत्याः भावार्थम् अवगन्तुम् अस्माभिः तत्र कतिचन पदानि, आङ्ग्लपदानि अपि अस्माभिः उपयोक्तव्यानि भवन्ति। तस्य तौलनिकं विश्लेषणम् अपि करणीयं भवति। अहं यथा पूर्वम् उक्तवान्, धर्मस्य आधारेण, धर्मस्य पुरुषार्थानाञ्च आधारेण या जीवनपरम्परा अत्र निर्मिता, भारतभूमौ या जीवनशैली निर्मिता, तस्य मूलतत्त्वं यदस्ति तदेव अस्माभिः सा एव संस्कृतिः इति मन्तव्यम्। संस्कृति शब्दस्य अवगमनाय अन्यानपि कतिचन शब्दान् वयम् अवगच्छामः।
सामान्यम् उदाहरणम् एतदपि कथ्यते यत् तत्र प्रकृतिः विकृतिः संस्कृतिः इति शब्दत्रयं स्वीकरोतु। प्रकृतिः सामान्यतः बहुधा अहमपि भाषणेषु वदामि यत् सभायां यदा एवम् उपविशति उपवेशनसमये भाषणं शृण्वन् भवति, किञ्चित् भवान् पूर्वमेव श्रान्तः अस्ति इति चिन्तयतु, दीर्घकालं भाषणं भवति, तदा मुखे जृम्भणम् आगच्छति, यानिङ्ग् इति आङ्ग्लभाषायां कथ्यते। एवं जृम्भणस्य आगमनं प्रकृतिः। केचन जनाः जृम्भणं यदा आगच्छन्ति हा इति सशब्दं जृम्भणं कुर्वन्ति अथवा हा इति मुखम् उद्घाट्य जृम्भणं करोति, सा विकृतिः इति कथ्यते। तर्हि किञ्चित् मुखे हस्तं स्थापयित्वा जृम्भणं करोति, तर्हि सा संस्कृतिः इति कथ्यते। परिष्कृता जीवनशैली व्यक्तेः संस्कारेण व्यक्तिजीवने परिष्कारः भवति। व्यक्तेः व्यवहारे परिष्कारः भवति, चिन्तनशैल्यां परिष्कारः भवति, दृष्टौ परिवर्तनं भवति, विचारे परिवर्तनं परिष्कारः सर्वत्र परिष्कारः भवति। दृष्टौ विचारे व्यवहारे सर्वत्र परिष्कारः भवति। एवं व्यक्तेः परिष्कृतव्यवहारेण समाजजीवने अपि समूहजीवने अपि केचन एवं कालक्रमशः नियमानां कारणेन आदर्शाणां कारणेन तस्य समाजस्य नेतॄणां नेतारः धार्मिकनेतारः भवन्ति, शैक्षिकनेतारः भवन्ति, आर्थिकनेतारः भवन्ति, सामाजिकनेतारः भवन्ति, प्रशासनिकनेतारः भवन्ति। ये प्रमुखाः समाजे आदर्शभूताः नेतृत्वस्थाने भवन्ति, तेषाम् उपदेशेन कथाकाराः, प्रवचनकाराः, धर्मगुरवः एते सर्वे विचारान् समाजाय जनेभ्यः यच्छन्ति। तेषां श्रवणेन अपि च तेषां प्रमुखजनानां ज्येष्ठानां व्यवहारदर्शनेन समाजे अपि सर्वे तस्य अनुसरणं कुर्वन्ति। महाजनाः येन मार्गेण गतवन्तः तं मार्गमेव सर्वे अनुसरन्ति इति कारणेन समाजजीवने अपि सर्वेषां जनानां सामूहिकजीवने अपि परिष्कारः भवति, संस्कारः भवति, आदर्शः स्थापिताः भवन्ति। तेषाम् आदर्शाणां कारणेन तस्य यत् तत्त्वानि यानि भवन्ति, सत्त्वं यद् भवति, सा एव संस्कृतिः इति कथ्यते। संस्कृतिः इति यथा व्यक्तेः आचरणे व्यवहारे आदर्शः भवति, समाजस्य आचरणं व्यवहारः शैली रीतिनीति यत् नियमेन विना अपि समाजः धर्मतत्त्वानाम् अनुसरणं यदा करोति, परन्तु अघोषितं परन्तु अनुसृयमाणं यत् जीवनदर्शनं भवति या जीवनशैली भवति, तामेव संस्कृतिः इति वदन्ति। सा तस्य समाजस्य संस्कृतिः इति। हिन्दूधर्मस्य आधारेण हिन्दुसमाजे सहस्रवर्षैः तत्र
ऋषिमुनीनां साधुसन्तजनानां तपस्विनां विदुषाम् उपदेशेन जनानां या जीवनशैली भवति सा संस्कृतिः भवति। संस्कृत्याः वर्धने, संस्कृत्याः सुगन्धे तत्र साहित्यं, संगीतं, नृत्यं, विविधकलाः एताः सर्वाः अपि संस्कृत्याः वाहिकाः अपि संवर्धकाः अपि परम्परया आङ्ग्लभाषायां कथ्यते किल जनरेशन टू जनरेशन अग्रिम सन्तत्यै निरन्तरतया प्रवाहरूपेण एतत् प्रापयन्ति। तदर्थमपि काश्चन व्यवस्थाः अपि भवन्ति समाजे। प्रत्येकं समाजे संस्कृत्याः निरन्तरप्रवाहाय काचित् व्यवस्थाः अपि भवन्ति। एतमेव विषयम् इतोपि अवगन्तुम् अन्यान् द्वित्रान् शब्दान् अपि पश्यामः। इंग्लिश भाषायां सिविलाइजेशन इति शब्दः अस्ति। हिंदी भाषायां सभ्यता इति शब्दः प्रयुज्यते। कन्नड मलयाळादि इतरासु कासुचित् भाषासु नागरिकता इत्यपि शब्दः प्रयुज्यते। नगरस्य जीवनशैली एव नगरे जनानां जीवनस्य यत् परिष्कृतम् आदर्शभूतं रूपं भवति सा एव नागरिकता अथवा सभ्यता इति कालक्रमशः कथ्यते। परन्तु संस्कृत्याः नागरिकतायाः सभ्यतायाः कश्चन भेदः अस्ति एतयोर्द्वयोर्मध्ये। यथा सभ्यतायां नागरिकतायां कालदेशानुगुणं मध्ये मध्ये परिवर्तनं भवति। समये समये परिवर्तनं भवति अथवा न्यू एडिशन इति कथ्यते किल नूतनं योजितमपि भवति, कालबाह्यं परित्यक्तमपि भवति। धर्मतत्त्वानि संस्कृतितत्त्वानि तानि सार्वकालिकानि सार्वदेशिकानि च। सभ्यता संस्कृत्याः अभिव्यक्तेः रूपं। संस्कृतिः समाजस्य आत्मतत्त्वं चेत् सभ्यता नागरिकता तस्याः बाह्य प्रतिरूपं। मंदिरे गोपुरं शिल्पकला इत्यादि सभ्यता विषयः। परन्तु तत्र गर्भगृहे प्राणप्रतिष्ठानन्तरं या भगवतः तत्र सान्निध्यमस्ति सा तत् सान्निध्यं संस्कृति प्रतिरूपं। संस्कृतिः इत्युक्ते भगवतः सान्निध्यं। मंदिरे भगवतः सान्निध्यं यथा अस्ति तथा। गोपुरादीनि शिल्पकला इत्यादि तस्य सभ्यता रूपम् इति चिन्तयतु। एकं किञ्चन सामान्यम् उदाहरणं मया उक्तम्। अद्य संस्कृत्याः विषये जनानां भारते संस्कृत्यः अनेकाः सन्ति इति वदन्ति। सभ्यतानां नागरिकतायाम् इदानीं कला संगीतादिषु संस्कृत्याः अभिव्यक्तिरूपेषु तत्र भेदाः सन्ति। मंदिररचनायां भिन्न भिन्न भेदाः भवन्ति, संगीतविधानेषु भेदाः भवन्ति, नृत्यविधानेषु भेदाः भवन्ति, भाषाभेदाः भवति, कथासु प्रभेदाः भवन्ति। अभिव्यक्तिषु भिन्न भिन्न रूपभेदं दृष्ट्वा
संस्कृत्यामेव भेदः अस्ति इति यत् आङ्ग्लेयानां चिन्तनम् अद्य भारते अपि आगतम्। तत् सूक्ष्मम् अस्माभिः अवगन्तव्यम्। संस्कृति एका एव भवति, तस्याः एकस्याः संस्कृत्याः अभिव्यक्तिषु भेदाः सन्ति। ते भेदाः विविधताः, परन्तु तासु विविधतासु आत्मभूता एकता अस्ति। एकता एका एव भवति, विविधताः बह्व्यः। केचन जनाः विविधतां केवलं पश्यन्ति। वयं विविधतायाम् एकतां पश्यामः। यतः विविधतायाः सौन्दर्यम् एकतायाः शक्तेः कारणतः एव स्थायी भवति। अतः एकता अपि अपेक्षिता। एषा हिंदू संस्कृतिः संपूर्णे भारते वा भारतीयाः विश्वे यत्र कुत्रापि सन्ति तत्र सर्वत्र समाना एव। सहस्रवर्षपूर्वं, दशसहस्रवर्षपूर्वम्, इतोपि पूर्वं वा अद्य वा सर्वेषु कालेषु एषा संस्कृतिः समाना एव अस्ति। सा एका एव अस्ति। सा सांस्कृतिकधारा अव्याहतरूपेण, अबाधितरूपेण, अविच्छिन्नरूपेण प्रवाहमाना आगता अस्ति। तत् कथम् इति पृष्टे सति तत्रापि संस्कृत्याः किञ्चन हिंदू संस्कृत्याः वैशिष्ट्यं यत् समाजव्यवस्थायां सा सन्तत्याः अनन्तरं सन्ततिः प्रतिसन्तति तत्र संस्कृता भवेत् इति तदर्थं व्यवस्थाः अपि कल्पिताः। यथा तत्र कुटुम्बव्यवस्था अस्ति। कुटुम्बं किञ्चन एकं लघु रूपं तत् विश्वस्य। ऋग्वेदतः एव विश्वं यत्र विश्वं भवत्येकनीडम् इति ततः आरब्धम् एतत् चिन्तनं। किञ्चन उदाहरणं मया पुस्तके पठितमासीत्। कश्चन अधिकारी कर्नाटके कार्यानेन गच्छति स्म। कुत्रापि मार्गपार्श्वे यदा स्थितवान् तत्र गीजगपक्षिणः सुन्दररवं श्रुतवान्, दृष्टवान्। तस्य नीडं दृष्टं। चालकम् उक्तवान् तत् नीडं कर्तयित्वा आनयतु, अहं गृहे स्थापयामि इति। चालकः वृक्षसमीपे गत्वा अधः अवतीर्य समीपे गत्वा तत्र विद्यमानं कृषकं पृष्टवान्, भवान् तद् कर्तयित्वा ददाति वा इति। तदा सः कृषकः दण्डं गृहीत्वा कोपेन उक्तवान्, तस्मिन् नीडे पक्षिणः शावकाः सन्ति। यदि भवान् तद् कर्तयित्वा नयति तर्हि यदा माता आगच्छति तदा मातुः दुःखं कियत् भवेत् इति। चालकः आगत्य तं तथाकथित शिक्षित जनम् अधिकारिणम् उक्तवान्। अधिकारी स्वस्य दोषम् अवगतवान्, मौनं ततः गतः। परन्तु सामान्यः कृषकः, अशिक्षितः ग्रामजनः अपि एतं तत्र पशुपक्षिणाम् अपि संवेदनां कथं जानाति।
तत् अस्माभिः शैशवतः गृहे एव व्यवस्थारूपेण वयं व्यवस्थया एव संस्कारं प्राप्नुमः। कुटुम्बे सर्वे अपि बान्धवाः एव, सर्वे आत्मीयतया वसन्ति। तत् कुटुम्बं यदा किञ्चित् बन्धुवर्गं प्रति विशालं भवति, सर्वानपि वयं नाम्ना न वदामः, संबोधनं नाम्ना संबोधनं कुर्मः। मामा काका सर्वेषां विषयेपि ग्रामजनाः अपि भवतु, ज्येष्ठाः सन्ति चेदपि, ज्येष्ठाः एकेपि ज्येष्ठाः भवन्ति, वयं बन्धुवाचकशब्देन संबोधनं कुर्मः। कनीयाः कनीयां सह यदि भवन्ति तेषामपि अण्णा तम्मा अक्का इत्येव संबोधनं कुर्मः। कर्मकरान् अपि तथैव संबोधनं कुर्मः, ग्रामजनान् सर्वान् अपि। एवम् एतद् बन्धुत्वस्य शिक्षणं गृहे यद् भवति, पशुपक्षिणां विषये अपि तथैव। पशूनाम् अपि माता इति वदामः। गृहे अस्माकं माता यथा अस्ति तथा पशूनामपि, धेनोः अपि माता इति संबोधनं भवति, गोमाता इति कथ्यते। एवं तत् गृहस्य, कुटुम्बस्य, अनन्तरं परिवारस्य, अनन्तरं ग्रामस्य सामान्य कुटुम्ब बन्धुत्वतः विश्वबन्धुत्वपर्यन्तं यत् शिक्षणं भवति तद् गृहे भवति, सः संस्कारः भवति। पुनः शिक्षणानन्तरं यथा इदानीं मातृदेवो भव इति केवलं मातुः विषये न, तत्र भूमिमाता, गोमाता, सृष्ट्यामपि सर्वस्यापि वयं मातृत्वेन पश्यामः। मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, ब्रह्मचर्यं, गार्हस्थं, वानप्रस्थं, सन्यासः, एषा काचित् व्यवस्था। एवं प्रकारेण बह्व्यः व्यवस्थाः कल्पिताः, उत्सवाः कल्पिताः। आवर्षम् उत्सवाः भवन्ति। मन्दिराणि, मन्दिरेषु, ग्राममन्दिरे ग्रामस्य सर्वे जनाः, तेषां जातिभेदः भवेत्, मतभेदः भवेत्, सम्प्रदायभेदः भवेत्, तथापि सर्वे मिलित्वा ग्रामे द्वित्राणि मन्दिराणि सन्ति चेदपि सर्वमन्दिरेषु अपि सर्वे गच्छन्ति, सर्वे मिलित्वा तत्र कार्यक्रमेषु भागं वहन्ति। एवं व्यक्तिसंस्काराय, समाजसंस्काराय, सामूहिकसंस्काराय अपि बह्व्यः व्यवस्थाः कल्पिताः। अपि च सर्वत्र अध्यात्मदृष्टिः, इदानीं सङ्गीतं भवतु, नृत्यं भवतु, शिल्पकला भवतु, साहित्यं भवतु, सर्वत्र दृष्टिः का दीयते? धर्मार्थकाममोक्षाणां दृष्टिः एव दीयते, अध्यात्मदृष्टिः एव दीयते। वाग्व्यवहारादिषु अपि गृहे, समाजे, ग्रामे, यत्र कुत्रापि ये ये वाग्व्यवहाराः सन्ति, सर्वत्रापि सुमहती दृष्टिः भवति, संस्कारदृष्टिः भवति। इदानीं कश्चन कोऽपि मृतः इति चिन्तयतु, मरणशब्दः अस्माभिः ज्ञायते, परन्तु यदा कश्चन म्रियते, जनः मृतः भवति, अमुकः मृतः इति न वदामः वयं, माता मृता इति न वदामः, पितृव्यः मृतः इति न वदामः, दिवंगतः, स्वर्गं गतः, अब नहीं रहे हैं। हिंदी भाषायां कथ्यते चेत् वो अब नहीं रहे, मर गया इति न वदति,
तो एवं सर्वत्र अपि वाग्व्यवहारेषु अपि कति व्यवस्थाः कल्पिताः। इदानीम् अपत्यानां बालानां नामकरणं कुर्वन्ति, देवदेवतानां नामानि अथवा गुणानां नामानि अथवा तीर्थानां नामानि। तो एवं नाम्नः आह्वानेन अपि नामकरणेन अपि राम इति नामकरणेन रामवत् भवितव्यम् इति काचित् दृष्टिः, तत्र कश्चन संस्कारः। तो एवं या व्यवस्था अस्ति समाजे, हिंदू समाजे, प्रत्येकं व्यवस्था प्रत्येकं परंपरा समयानुगुणं कालानुगुणं तत्र परिवर्तनेन सह समाज संस्कारस्य काचित् स्थायी व्यवस्था अस्ति। कथा कालक्षेपः, ग्रंथपारायण परंपरा, पर्वदिनेषु पुराण कथा श्रवण कार्यक्रमः। तो एवं प्रकारेण तत्र बह्व्यः व्यवस्थाः अपि कल्पिताः। एताः सर्वाः अपि व्यवस्थाः अद्य अस्माभिः कदाचित् न स्मर्यन्ते। नगरेषु निवसताम् अस्माकं तत्र काचित् त्रुटिः जाता चेदपि ग्रामेषु अथवा एवं बहुषु परिवारेषु कुटुम्बेषु ताः परंपराः जीवन्त्यः सन्ति। वस्तुतः तासां परंपराणाम् उज्जीवनस्य अथवा नवीकरणस्य अथवा पुनर्योजनस्य आवश्यकता अस्ति। तत्र गत 200 वर्षेषु विदेशीय विचारधाराणाम् अपि च विभजनकारी चिन्तनानां मतीय आक्रमणानां कारणेन काश्चन व्यवस्थाः दुर्बलतां गताः चेदपि तासां पुनः नवीन प्रकारेण तेषां तत्त्वानां पुनः अस्माकं जीवने व्यवहारे आनेतुं व्यावहारिकपक्षाः केचन चिन्तयितुं शक्यन्ते। तेषां व्यावहारिकपक्षाणां पुनश्चिन्तनाय आधारभूततत्त्वानि कानि? आधारभूततत्त्वानि तु अस्माकं दर्शनमेव। समता, समन्वयः, समरसता, ममता, विविधतासु एकता, एतादृश ये विषयाः सन्ति, एते एव अंशाः अस्मान् एकसमाजरूपेण एकराष्ट्ररूपेण अस्मान् गृहीत्वा धारयन्ति। बन्धुत्वेन अस्मान् बध्नाति, तदैक्यं रक्षति। तेन बलेन यदि वयं सांस्कृतिकदृष्ट्या धार्मिकदृष्ट्या एकीभूताः स्मः तर्हि तेन बलेन एव एषा संस्कृतिः, हिंदू संस्कृतिः, हिंदू धर्मः च रक्षितः स्यात्। हिंदू धर्म हिंदू संस्कृत्योः रक्षणेन केवलं हिंदू समाजः रक्षितः भवेत्। तदर्थं यत् सांस्कृतिक दर्शनमस्ति, हिंदू दृष्टिः अस्ति, हिंदू चिन्तनमस्ति, तदस्माभिः अवगन्तव्यमस्ति। हिंदू संस्कृत्यां न केवलं मानवानां चिंता, पशुपक्षिणां चिंता अस्ति, वृक्षलतादीनां चिन्तनमस्ति, आकाश जल वायु भूमि
इत्यादीनां सर्वेषां चिन्तनमस्ति, चराचरसृष्ट्याः चिन्तनमस्ति, तस्याः सर्वस्याः रक्षणस्य चिन्तनमस्ति, समन्वयस्य, सहकारस्य, सहजीवनस्य, सहगमनस्य, सहयोगस्य चिन्तनमस्ति। एवं एतादृशी या परंपरा अस्ति सा सांस्कृतिक परंपरा, धार्मिक परंपरा, दर्शन परंपरा, त्याग परंपरा, ज्ञान परंपरा, सेवा परंपरा, एताः सर्वाः अपि परंपराः गंगारूपेण, अविरतरूपेण, निरन्तरं प्रवाहरूपेण आगताः सन्ति। तासाम् अग्रे अपि नयनम् अस्माकं कर्तव्यमस्ति। येन कर्तव्येन वयं शास्त्रेषु, वेदेषु, पुराणेषु, इतिहासग्रन्थेषु, विविध भारतीय भाषासु, तमिळ् तिरुक्कुरळ्तः आरभ्य, मराठी दासबोधतः आरभ्य, ज्ञानेश्वरीतः आरभ्य, तुलसी रामायणतः आरभ्य, एवं सर्वासु भाषासु यानि तत्त्वानि, ये उपदेशाः अस्मभ्यम् उक्ताः सन्ति, तान् अवगत्य वयम् अस्माकं नित्यजीवने व्यवहारे आनीय अस्माकम् अग्रिमसन्ततिम् अपि यदि वयं पाठयामः, अपि च अद्यतनस्य सांस्कृतिक प्रदूषणस्य वातावरणे अपि गृहेषु, विद्यालयेषु, मन्दिरेषु, अन्येषु सामाजिक कार्यक्रमेषु च अस्माकं हिंदू संस्कृत्युचितं, हिंदू परंपरा उचितं कार्यं, तां व्यवस्थां पुनः आनयामः। परोपकारः, जनसेवा, दया इत्यादि, करुणा, मैत्री इत्यादि भावान् वयं पुनः आनयामः, ऐक्यभावनाम् आनयामः, तर्हि एषा हिंदू संस्कृतिः रक्षिता भवेत्। एतद्विषये मया आरम्भे यानि पुस्तकानि उल्लिखितानि, एतादृशानि अन्यानि अपि पुस्तकानि भवेयुः। तानि अवगत्य वयं तत्रत्यान् अंशान् यदि अस्माकं बालान् यदि वयं वक्तुं शक्नुमः, तर्हि निश्चयेन विश्वस्य कल्याणं भवेत्। नमो नमः। अन्ते सैन् रेमोन् संस्कृतकेन्द्रस्य कार्यकर्त्रीं राजराजेश्वरी भगिनीं धन्यवादसमर्पणार्थम् आह्वयामि। नमो नमः। भावयामः यत् अद्यतन भाषणं सर्वेभ्यः स्फूर्तिदायकम् आसीत् इति। सनातनसंस्कृतिः, परम्परा च अस्माकम् अस्तित्वस्य प्रमुखं भागद्वयं, तस्य रक्षणम् अस्माकं दायित्वं च इति अस्माभिः अवगन्तव्यम्। अस्मिन् विषये श्रीमान् कृष्णशास्त्री महोदयः उत्तमरीत्या अस्मान् बोधितवान् इति महते सन्तोषाय। महोदयाय हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागम्
ऊढवद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।